तये नमः हनुमान श्रीहनुमानस्तोत्र पाठ अवश्य करावा चला श्रवण करूया ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनोकसांवरिष्ठाय वशिने वनवासिने निमक्नाय महीयसे अञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयज्ञाय सर्वक्लेशहराय च नेदिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूलसर्पवृश्चिकविवृते महाबलाय वीराय चिरञ्जीवीन उद्धृते हारिणे वज्रदेहाय चोलङ्घितमहाब्धये बलिनामाग्रगण्याय नमो नः हि मारुते लाभदोषि त्वमेवाशु हनुमन् राक्षसान्तक यशोजयाञ्च मे देहि शत्रून्नाशय नाशय, नाशय स्वाश्रितानामभयदं य एवं स्तौति मारुतिं हानिकुतो भवेत्तस्य सर्वत्र विजयी भवेत्